शिवनाभाष्टोत्तरशतकम्। शिवो महेश्वरो शम्भो पिनाकेशशिरेकः वामदेवो विरूपाक्षो अपर्थ्ये नीललोहिताः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिबिविष्टो अम्बिको नादो श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश सीतिकण्ठः शिवप्रियः उग्रः कपाले कामारी अन्धकासुरसुतनः गङ्गाधरो ललाटाक्षो कालकालकृपानिधिः भीमा परशु हस्तश्च मृगापाणे जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभरूढो भस्मोढलितविक्रमः सामप्रियस्वरमयस्त्रयिमूर्तिरणीश्वरः सर्वज्ञः परमात्मचः सोम सूर्याग्निलोचनः हवीरज्ञमयः सोम पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणानाथ प्रजापतिः हिरण्येन दत्तश्रो गिरीशो अनघः भुजङ्गभूषणो भर्गो गिरिधन्वो गिरिप्रियः वृत्तिभासस्फुरारतीन् भगवान् प्रमददीपः मृत्युञ्जया सूक्ष्मा तनुर्जगद्व्यापी जगद्गुरुः व्यामकेशो महासेना जनकश्चारुविक्रमः वृद्धो भूतपतिस्थाणोर्गिर्भुजो दिगम्बरः अष्टमूर्तेरनेकात्मा सात्विका शुद्धविग्रहः शाश्वतः कण्ठपरशुरजपाशविमोचकः मृडः पशुपतिर्देवो महादेवो अव्ययो हरिः पूषदन्तविधिव्यग्रो दक्षध्वारो हरो हरः भगनेत्रविधिव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदो अनन्तस्तारकः परमेश्वरः। ॐ